श्रीरङ्गनाथपादुकासहस्रं पद्धति 23 शेषपद्धतिः अनुष्टु सृष्टां भूमा वनन्तेन नित्यं शेषसमाधिना अहं सम्भावयामि त्वामात्मानमिव पादुके शालिनी पद्माभोगात् पादुके रङ्गभर्तुः पादस्पर्शाद् भोगमन्यं प्रपित्सोः शेषस्यैकां भूमिकामब्रवीत्त्वामाचार्याणामग्रणिर्यामुनेयः वसन्ततिलकम् शेषत्वमम्बयदि संश्रयदि प्रकामं त्वद्भूमिकां समधिगम्य भुजङ्गराजः त्वामेव भक्तिविनतैर्वहदां शिरोभिः काष्ठां गदं तदिह केशवपादरक्षे मा भूदियं मयि निषण्णपदस्य नित्यं विश्वम्भरस्य वहनाद्व्यथितेदि मत्वा धत्से बलाभ्यधिकया मणिपादुके त्वं शेषात्मना वसुमतीं निजयैव मूर्त्या सत्तादृशा निजबलेन निरूढकीर्तिशेषस्तवैव परिणामविशेष एषः रामेण सत्यवचसा यदनन्यवाह्यां वोढुं पुरा वसुमतीं भवती नियुक्ता शेषत्वसीमनियदां मणिपादरक्षे त्वामागमाकुलवधूमिव बालपुत्राः त्वद्रूपशेषशयितस्य परस्य पुंसः पादोपधानशयितामुपधानयन्ति मालिनी भरतशिरसि लग्नां पादुके दूरतस्त्वां स्वतनुमपि ववन्दे लक्ष्मणशेषभूतः किमिदमिह विचित्रं नित्ययुक्तशिषेवे दशरथतनयः सन् रङ्गनाथस्वमेव मन्दाक्रान्ता भूयो भूयस्तिमितचलिते यस्य सङ्कल्पसिन्धौ ब्रह्मेशानप्रभृदय इमे बुद्बुदत्वं भजन्ति तस्यानादेर्युगपरिणतौ योगनिद्रानुरूपं क्रीडातल्पं किमपि तनुते पादुके भूमिकान्या शिखरिणी अहीनात्मा रङ्गक्षितिरमणपादावनि सदा सदामिद्धं त्राणात् प्रथितनिजसत्रत्वविभवा अविद्यायामिन्या स्पृशसि पुनरेकाह पदवीं क्रतूनामाराध्या क्रतुरपि च सर्वस्त्वमसि नः आर्य बहुमुखभोगसमेतैर्निर्मुक्ततया विशुद्धिमापन्नैः शेषात्मिका पदावनि निषेव्यसे शेषभूतैस्त्वम् इति कवितार्किकसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य श्रीमद्वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे शेषपद्धतिस्त्रयोविंशी। ॐ